अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। छात्राणाम् आन्दोलनम् अन्ततः साफल्यम् आनीतवत्। झारखण्ड प्रशासनेन JSS-CGL इत्येतस्याः परीक्षायाः निरसनपरा छात्राणां याचना अभिस्वीकृता। परं केन्द्रीयान्वीक्षणाभिकरणेन विधास्यमानम् अन्वीक्षणम् आश्रित्य सम्प्रति छात्रान्दोलनप्रकरणं लम्बायमानम्। छात्राणां वक्तव्यं यत् सम्बद्धसूचना सम्प्रकाशनात् परं निश्चिता स्यात् अस्मदीया अग्रवर्तिनी नीतिः। प्रधानमन्त्रिणा नरेन्द्र मोदिना सद्य एव घोषिताः शक्तेः सप्तधाराः आश्रित्य केन्द्रीय मंत्री शिवराज सिंह चौहान इत्यसौ दापयेत् संकल्पविशेषम्। 47-द्विसहस्रतमाब्दं यावत् कृषि ग्रामीण विकासगतानाम् अग्रिमयोजनानां विषये कुर्यात् संवादं केन्द्रीय मंत्री। भारत थाईलैंड देशयोः मध्ये मैत्री इत्याख्यस्य संयुक्त सैन्याभ्यासस्य 15 संस्करणम् अद्य प्रभृति समारभते। मैत्र्याभ्यासस्य एतस्य उद्देश्यम् उभयोः देशयोः मिथः सैन्यसहयोगाय प्रोत्साहन प्रदानम् इति अस्ति। पश्चिमैष्या संघर्षसन्धेः अवसानात् परं तत्र पुनः उत्पन्नः संघर्षः। ईरान देशस्य नूतनाक्रमणपरा तर्जना। संयुक्तराज्य अमेरिका देशेन युद्धविरामसन्धेः अग्रे सारणं स्वपक्षतः निराकृतम्। क्रीडावार्तायां वर्ल्ड बैडमिंटन चैंपियनशिप इत्येतस्यां प्रतियोगितायाम् आयुष शेट्टी इत्यसौ आप्तवान् विशेषं जयम्। जगतः प्रथमक्रमिकं क्रीडकं शीयुकी इत्येतं पराजितवान् असौ। PV सिन्धु अपि आप्तवती सरलं जयम्। अद्य लक्ष्यसेनः तावत् एतस्यां प्रतियोगितायां कुर्यात् स्वीयाभियानस्य समारम्भम्। साम्प्रतं वार्ताः विस्तरेण। झारखण्ड राज्ये 24 दिनेभ्यः प्रवर्तमानं छात्रान्दोलनं स्वीकारात्मकं दृष्टिं गतम्। तत्र आन्दोलनकर्तॄणां छात्राणाम् अभियाचनां स्वीकुर्वता हेमंत सोरेन नेतृत्वयुतेन प्रशासनेन द्विवर्षपूर्वम् आयोजिता JSS-CGL इत्याख्या परीक्षा निरस्तीकरिष्यते इति निर्णयः कृतः। एतेन सहैव TDPL इत्येतन्नाम्ना अभिकरणेन राज्ये आयोजिताः सर्वाः अपि प्रतियोगिपरीक्षाः प्रशासनेन निरस्ताः सन्ति। अवधेयं यत् मुख्यमन्त्रिणः हेमंत सोरेन इत्येतस्य अध्यक्षतायां सोमवासरे समाचरिते मन्त्रिमण्डलोपवेशने कृतङ्गतायाः चर्चायाः अनन्तरम् एषः निर्णयः प्रतिपादितं गतः। ऑपरेशन हुआ ही है तो पूरे तरीके से इसका ऑपरेशन होनी चाहिए। जो हमें जानकारी CGL को लेकर हम लोग के समक्ष बताया गया और उस तथ्यों को समझ बुझने के बाद आज कैबिनेट ने JSS-CGL को भी रद्द करने का निर्णय लेगा। तावत् JSS-CGL इत्येतासाम् अथ TDPL इत्येतद्वारा आयोजिताः सर्वाः परीक्षाः निरस्तीकरिष्यन्ते इति सम्बद्धां मुख्यमन्त्रिणः घोषणाम् अभिलक्ष्य छात्रनेता देवेन्द्रनाथ महतो इत्येषः उक्तवान् यत् सः स्वीयम् अनशनम् अवरोद्धुं तत्परः अस्ति, परं प्रशासनम् आश्वासनं प्रकाशयेत् यत् भविष्ये परीक्षायाः प्राक् प्रश्नपत्रप्रकटीकरणपराः घटनाः नैव भविष्यन्ति। अभी हम ऑफिशियल नोटिस का इंतज़ार में हैं। हम क्या करें कि हम CBI जांच, CID जांच रद्द बहुत देखा है अपना जीवन में। मेरा कहना है कि हमको ऐसा सिस्टम चाहिए जिसमें सरकार हमको गारंटी दे कि फ्यूचर में कभी और दोबारा पेपर लीक ना हो, धांधली ना हो। जो अभी 7वां 8वां मैट्रिक इंटर में जो है वो जो आने वाले समय पे प्रतियोगी परीक्षा का फेस करेंगे, वो कुर्बानी उनको ये कुर्बानी न देना पड़े जो हम लोग को देना पड़ रहा है। मैं नहीं चाहता हूँ कि दूसरा किसी और माँ का बेटा इस तरह का कुर्बानी दे। ये लड़ाई अंतिम हो
मेरा ये इच्छा है। केंद्रीय कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहान कृषि ग्रामीण विकास मंत्रालयस्य अधिकारिभ्यः सप्तधारा शक्ति इत्येतत् सम्बद्धं संकल्पं प्रदास्यति। प्रधानमन्त्रिणा नरेन्द्र मोदिना स्वतन्त्रता दिवसावसरे घोषितस्य शक्ति की सप्तधारा इत्येतस्य अन्तर्गतं केन्द्रीय मंत्री शिवराज सिंह चौहान अद्य नवदिल्ली स्थिते पूसा परिसरे निज मन्त्रालयद्वयस्य विभागीयाधिकारिभ्यः संकल्पं प्रदास्यति। एतस्मिन् संवादे विभागानां प्रारूपनिर्माणाय लखपति दीदी इत्येतस्याः योजनायाः विस्ताराय अथ ग्रामीणकृषकाणां हिते महत्त्वपूर्णाः निर्णयाः स्वीकृताः भवेयुः। उपवेशनस्य उद्देश्यं 47-अधिक-2000 यावत् विकसितभारतस्य संकल्पे कृषिगतं ग्रामीणविकासं च अभिलक्ष्य सुष्ठु कार्ययोजनायाः निर्माणम् अस्ति। भारतीय जनता पार्टी इत्येतस्य दलस्य अध्यक्षः नितिन नवीनः गतदिने निज नूतनदलस्य घोषणां कृतवान्। एतस्मिन् दले 13 उपाध्यक्षाः अथ 8 राष्ट्रियमहामन्त्रिणः सन्ति। घोषणायाः अनुसारं स्मृतिः ईरानी राष्ट्रियमहामन्त्री, वसुन्धरा राजे इत्येषा राष्ट्रियोपाध्यक्षा अथ BL सन्तोषः सङ्घटनमहामन्त्रिपदभारं सम्भालितवन्तः। अवधेयं यत् दलेन उत्तरप्रदेश विधानसभा निर्वाचनम् अभिलक्ष्य दलस्य संघटनं कृतमस्ति। दले उत्तरप्रदेशस्य 6 पदाधिकारिणः सम्मिलिताः सन्ति। तथैव राजस्थानराज्यस्य 3, दिल्लीतः 6, महाराष्ट्रतः 4, उत्तराखण्ड, ओडिशा, आन्ध्रप्रदेश, पञ्जाब, बंगाल, केरलं, बिहार राज्येभ्यः पदाधिकारिद्वयं समाहिताः सन्ति। राष्ट्रीय परीक्षाभिकरणे परीक्षा व्यवस्थामालक्ष्य प्रशासनेन कठोर दृष्टिः प्रकटिता। केन्द्रीय शिक्षा मंत्री प्रहलाद जोशी इत्येषः उच्च शिक्षा विभागस्य सचिवः राष्ट्रीय परीक्षाभिकरणस्य महानिदेशकेन अथ अन्यैः वरिष्ठैः अधिकारिभिः समं गतदिने उपवेशनं समाचरितवान्। उपवेशने राष्ट्रीय परीक्षाभिकरणस्य प्रवर्तमानव्यवस्थायाः अथ परीक्षासम्बद्धानां प्रकरणानां समीक्षा समाचरितं गता। तत्रैव अत्र उपवेशने प्रतिपादितं गतं यत् राष्ट्रीय परीक्षाभिकरणात् 50तः अधिकं कर्मचारिणः निष्कासितं गताः सन्ति। तथैव मुख्य प्रौद्योगिक्याः अधिकारिपदाय, मुख्य वित्ताधिकारी पदाय, मुख्य सूचना सुरक्षाधिकारी पदाय, महाप्रबन्धक परीक्षा सुरक्षादीनां 9 पदानां कृते विज्ञापनं प्रकाशितं गतम् अस्ति। एतदर्थं नियुक्तिप्रक्रिया प्रवर्तमाना अस्ति इत्यपि तत्र प्रतिपादितं गतम्। ऐषमः जून् मासिकीं UGC नेट इत्येतां परीक्षामवलम्ब्य राष्ट्रियपरीक्षाभिकरणेन बृहन्निर्णयः गृहीतः अस्ति। आङ्ग्लभाषा, वाणिज्यशास्त्रं, समाजशास्त्रं च इत्येतेषां 3 विषयाणां परीक्षा तावत् अधुना पुनरपि आयोजिता भविष्यति। एतदर्थं परीक्षासमायोजनं सेप्टेम्बर् मासस्य 9-10 दिनाङ्कयोः निर्धारणं प्रख्यापितमपि जातमस्ति। तत्रैव राष्ट्रियपरीक्षाभिकरणानुसारेण आङ्ग्लभाषा, वाणिज्यशास्त्रं, समाजशास्त्रं च इत्येतेषां 3 विषयाणाम् ऐषमः प्रश्नपत्राणां विस्तृतायाः समीक्षायाः परम् अनेकत्रुटीनां प्रकाशनं जातम्। एतदर्थं हि एतेषां 3 विषयाणां जून् मासिकीं परीक्षां निरस्य साम्प्रतम् एतदर्थं सेप्टेम्बर् मासे ऐषमः UGC नेट इत्येतत् परीक्षासमायोजनं स्यात् इति अवधेयम्। निखिले अपि देशे ऑगस्ट मासस्य 9 दिनाङ्कतः आरब्धं हर घर तिरंगा इति विशेषाभियानं ह्यः भव्यतया सम्पन्नम् अभवत्। एतेषु दिवसेषु देशस्य सर्वेषु प्रदेशेषु त्रिवर्णध्वजयुतेन यात्रापरेण अभियानेन जनैः स्वगृहेषु त्रिवर्णध्वजस्थापनेन सह राष्ट्रध्वजं प्रति सम्माननस्य सन्देशः सर्वतः ख्यापितः। आहत्य एषु 9 दिनेषु नागरिकैः त्रिवर्णध्वजेन सह देशभक्तेः न्यादर्शः सगौरवं विशेषतः हि प्रदर्शितः।
मध्यप्रदेशस्य बुरहानपुरे देशभक्तेः सङ्गीतस्य च मनोरमः सङ्गमः दृष्टिपथम् आयातः। माइक्रोविजन अकादमी इत्यत्र गिनीज वर्ल्ड रिकॉर्ड इत्येतेन संयुतायाः बहुभाषिगायिकायाः सुचेता सतीश इत्येतस्याः वन्दे मातरम् बियॉन्ड बॉर्डर्स इत्याख्यस्य विशेषसङ्गीतप्रकल्पस्य लोकार्पणं सद्य एव जातम्। वन्दे मातरम् इत्येतस्मिन् विशेषसङ्गीतप्रकल्पे सुचेता इत्येतया 7 संख्याकासु भारतीयभाषासु स्वस्वरः प्रदत्तः। ध्यातव्यमस्ति यत् अत्र एताः भाषाः समेत्य अरबीभाषायाः अपि कश्चन विशेषः अंशः सम्मिलितः अस्ति। भारत थाईलैंड मध्ये संयुक्त सैन्याभ्यासस्य मैत्री इत्येतस्य 15 संस्करणे तत्र सहभागितां कर्तुं भारतीय सेनायाः दलमेकं थाईलैंड देशं गतः। एषः अभ्यासः अद्य प्रभृति आरभ्य मासान्तं यावत् थाईलैंड देशस्य सूरत्थाने स्थिते विभावादे रंगसिट इत्यत्र स्थात्रे आयोजितः स्यात्। एतस्मिन् अभ्यासे उभयदेशतः 85 सैनिकाः सहभागितां समाचरन्ति। भारतीयदले तावत् 9 गोर्खा राइफल्स् इत्येतस्य सैनिकाः अपि सम्मिलिताः सन्ति। अत्र मुख्यतः अरण्ययुद्धं लक्ष्यीकृत्य सेनाद्वयम् अभ्यासं करिष्यति। अवधेयं यत् 2006 तमे वर्षे समारब्धः मैत्रीख्याख्यः अभ्यासः उभयोः देशयोः सेनामध्ये सहयोगसामञ्जस्य सुदृढीकरणाय महत्त्वपूर्णमञ्चत्वेन अस्ति। पश्चिमैशिया संघर्षसन्धेः अवसानात् परं पुनः तत्र संघर्षः उत्पन्नः। संयुक्त राज्य अमेरिका देशेन युद्धविरामसन्धेः अग्रेसारणं स्वपक्षतः सर्वथा निराकृतमस्ति। एतन्मध्ये ईरान देशस्य नूतनाक्रमणपरा तर्जनापि प्रकाशपथम् आयाता अस्ति। क्रीडावार्तायां बेल्जियम देशः दावानलस्य भयावहं रूपं सम्मुखीकरोति। हाइफेन्स इत्येतत् सम्बद्धवनक्षेत्रे दावानल दुष्प्रभावकारणात् चतुर्दिक्षु धूमावरणम् अथ भृशम् अग्निताण्डवं दृश्यमानमस्ति। समग्रतः एतेन तत्रत्यं वनजीवनं सम्बद्धक्षेत्रीयं मानवजीवनं च बहुधिकं दुष्प्रभावितं जातमस्ति। वस्तुतः वनक्षेत्रस्य महीयान् खण्डः एतत् क्रमिकाभ्याम् अधिकातपशुष्कता कारणाभ्यां प्रबलदावानलेन त्रस्तः अस्ति। तावत् तत्रत्यं प्रशासनं समस्यामेताम् अपाकर्तुं यथा शक्यं साहाय्योद्धारकार्याणि सम्पादयत् अस्ति। साम्प्रतं क्रीडावार्ता वर्ल्ड बैडमिंटन चैंपियनशिप इत्येतस्याः प्रतियोगितायाः पुरुषैकलवर्गे भारतीयक्रीडकः आयुष शेट्टी इत्यसौ विशिष्टं प्रदर्शनं विधाय स्वकीयं विजयाभियानं समारब्धवान्। 21 वर्षदेशीयः आयुष शेट्टी इत्यसौ ह्यः तावत् गतविश्वविजेतारं जगतः प्रथमक्रमिकं च क्रीडकं शीयूची इत्येतं 14-21-21-13 19-21 इत्यङ्कान्तरालैः पराजित्य अग्रिमे क्रमे स्वप्रवेशं सुनिश्चितवान्। वर्ल्ड बैडमिंटन चैंपियनशिप इत्येतस्याः प्रतियोगितायाः महिलैकलवर्गे पीवी सिन्धु अपि सरलं जयम् आप्तवती। तावत् पुरुषैकलवर्गे अद्य लक्ष्यसेनः अपि एतस्यां प्रतियोगितायां स्वीयाभियानस्य समारम्भं कर्तुं सिद्धः अस्ति। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।